नमस्कार. संस्कार मालेच्या पुढील भागामध्ये मागील घेतलेला भगवद्गीतेचा अध्यायातील 10 श्लोकांची आवृत्ती आणि पुढील श्लोकांच्या संथेला सुरुवात करणार आहोत. ओम श्री परमात्मने नमः. ओम श्री भगवानुवाच. ऊर्ध्वमूलमदशाखमश्वत्थं प्राहुरव्ययं छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्. अधश्चोर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रबालाः. अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके. न रूपमस्येह तथोपलभ्यते नान्दो न चादिर्न च सम्प्रतिष्ठा. अश्वत्थमेनौ सुविरूढमूलमसङ्गशस्त्रेण दृढेन छित्त्वा. ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः. तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्ति प्रसृता पुराणी. निर्मानमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामाः. द्वन्द्वैर्विमुक्ता सुखदुःखसंज्ञैर्गच्छन्त्यमूढा पदमव्ययं तत्. न तद्भासयते सूर्यो न शशाङ्को न पावकः. यद्गत्वा न निवर्तन्ते तद्धामो परमं मम. ममैवांशो जीवलोके जीवभूतः सनातनः. मम षष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति. शरीरं यदवाप्नोति यच्चाव्युत्क्रामतीश्वरः. गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात्. श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च. अधिष्ठाय मनश्चायं विषयानुपसेवते. उत्क्रामन्तं अस्थितं वापि भुञ्जानं वा गुणान्वितं. विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः. यतन्तो योगिनश्चैनं यतन्तो योगिनश्चैनं यतन्तो योगिनश्चैनं यतन्तो योगिनश्चैनं यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं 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 पश्यन्त्यात्मन्यवस्थितं. यतन्तोऽप्यकृतात्मानो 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 नैनं पश्यन्त्यचेतसः नैनं पश्यन्त्यचेतसः नैनं पश्यन्त्यचेतसः नैनं पश्यन्त्यचेतसः नैनं पश्यन्त्यचेतसः. यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त्यचेतसः. यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त्यचेतसः. यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त्यचेतसः. यदादित्यगतं तेजो यदादित्यगतं तेजो यदादित्यगतं तेजो यदादित्यगतं तेजो यदादित्यगतं तेजो जगद्भासयतेऽखिलं जगद्भासयतेऽखिलं जगद्भासयतेऽखिलं
जगद्भासयतेऽखिलं जगद्भासयतेऽखिलं यच्चन्द्रमसि यच्चाग्नौ यच्चन्द्रमसि यच्चाग्नौ यच्चन्द्रमसि यच्चाग्नौ यच्चन्द्रमसि यच्चाग्नौ यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम् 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 यदादित्यगतं तेजो जगद्भासयतेऽखिलं यच्चन्द्रमसि यच्चाग्नौ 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 तत्तेजो विद्धि मामकम् गामाविश्य च भूतानि गामाविश्य च भूतानि गामाविश्य च भूतानि गामाविश्य च भूतानि धारयाम्यहमोजसा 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 पुष्णामि चौषधी सर्वा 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 सोमो भूत्वा रसात्मकः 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 गामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधी सर्वा सोमो भूत्वा रसात्मकः गामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधी सर्वा सोमो भूत्वा रसात्मकः गामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधी सर्वा सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा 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 प्राणिनां देहमाश्रितः प्राणिनां देहमाश्रितः प्राणिनां देहमाश्रितः प्राणिनां देहमाश्रितः प्राणिनां देहमाश्रितः प्राणापानसमायुक्त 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 पचाम्यन्नं चतुर्विधं पचाम्यन्नं चतुर्विधं पचाम्यन्नं चतुर्विधं पचाम्यन्नं चतुर्विधं पचाम्यन्नं चतुर्विधं पचाम्यन्नं चतुर्विधम् अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्त पचाम्यन्नं चतुर्विधम् अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्त पचाम्यन्नं चतुर्विधम् अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः
प्राणापानसमायुक्त पचाम्यन्नं चतुर्विधम् अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्त पचाम्यन्नं चतुर्विधम् सर्वस्य चाहं हृदि सन्निविष्टो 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 मत्तः स्मृतिर्ज्ञानमपोहनं च मत्तः स्मृतिर्ज्ञानमपोहनं च मत्तः स्मृतिर्ज्ञानमपोहनं च मत्तः स्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदैश्च सर्वैरहमेव वेद्यो वेदैश्च सर्वैरहमेव वेद्यो वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृत् वेदविदेव चाहं वेदान्तकृत् वेदविदेव चाहं वेदान्तकृत् वेदविदेव चाहं वेदान्तकृत् वेदविदेव चाहं सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृत् वेदविदेव चाहं सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृत् वेदविदेव चाहं सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृत् वेदविदेव चाहं सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृत् वेदविदेव चाहं दवामिवौ पुरुषौ लोके दवामिवौ पुरुषौ लोके दवाविमौ पुरुषौ लोके दवामिमौ पुरुषौ लोके दवाविमौ पुरुषौ लोके दवाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च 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 क्षरः सर्वाणि भूतानि क्षरः सर्वाणि भूतानि क्षरः सर्वाणि भूतानि क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते कूटस्थोऽक्षर उच्यते कूटस्थोऽक्षर उच्यते कूटस्थोऽक्षर उच्यते कूटस्थोऽक्षर उच्यते दवामिमौ दवाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते दवामिमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते दवामिमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते दवामिमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वन्य
उत्तमः पुरुषस्त्वन्य उत्तमः पुरुषस्त्वन्य उत्तमः पुरुषस्त्वन्य उत्तमः पुरुषस्त्वन्य उत्तमः पुरुषस्त्वन्य परमात्मेत्युदाहृतः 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 यो लोकत्रयमाविश्य यो लोकत्रयमाविश्य यो लोकत्रयमाविश्य यो लोकत्रयमाविश्य बिभर्त्य व्यय ईश्वरः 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 उत्तमः पुरुषस्त्वन्य परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य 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 बिभर्त्य व्यय ईश्वरः यस्मात्क्षरमतीतोः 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 मक्षरादपि चोत्तमः मक्षरादपि चोत्तमः मक्षरादपि चोत्तमः मक्षरादपि चोत्तमः मक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च अतोऽस्मि लोके वेदे च अतोऽस्मि लोके वेदे च अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः प्रथितः पुरुषोत्तमः प्रथितः पुरुषोत्तमः प्रथितः पुरुषोत्तमः प्रथितः पुरुषोत्तमः यस्मात्क्षरमतीतोः मक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यस्मात्क्षरमतीतोः मक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यस्मात्क्षरमतीतोः मक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यो मामेवमसम्मूढो यो मामेवमसम्मूढो यो मामेवमसम्मूढो यो मामेवमसम्मूढो यो मामेवमसम्मूढो जानाति पुरुषोत्तमं जानाति पुरुषोत्तमं जानाति पुरुषोत्तमं जानाति पुरुषोत्तमं स सर्वविद् भजति मां स सर्वविद् भजति मां स सर्वविद् भजति मां स सर्वविद् भजति मां सर्वभावेन भारत सर्वभावेन भारत सर्वभावेन भारत सर्वभावेन भारत सर्वभावेन भारत यो मामेवमसम्मूढो जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वभावेन भारत यो मामेवमसम्मूढो
जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वभावेन भारत यो मामेव मसम्मूढो जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्र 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 मिदमुक्तं मया नघ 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 एतद्बुद्ध्वा बुद्धिमान् स्यात् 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 कृतकृत्यश्च भारत कृतकृत्यश्च भारत कृतकृत्यश्च भारत कृतकृत्यश्च भारत कृतकृत्यश्च भारत इति गुह्यतमं शास्त्र मिदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत इति गुह्यतमं शास्त्र मिदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत इति गुह्यतमं शास्त्र मिदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत इति गुह्यतमं शास्त्र मिदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत इति गुह्यतमं शास्त्र मिदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत इति गुह्यतमं शास्त्र मिदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे कृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः। ॐ श्रीमद्भगवद्गीतायां सूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमनामयोगो पंचदशोऽध्यायः। श्रीकृष्णार्पणमस्तु। पुढील भागामध्ये आपण संपूर्ण 15 वाद्य म्हणणार आहोत। ओम स्वस्ति।